अथ श्री शिवरक्षा स्तोत्रम् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् सो भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम् सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री शिवरक्षा स्तोत्रम् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः
घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री सत्यनारायण स्तोत्रम् सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् अथ श्री शिवरक्षा स्तोत्रम् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्ष्यां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः
ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् सो भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री शिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् सो भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं
कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री शिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् सो भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे
प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्रीशिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्।
अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्रीशिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्।
श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्रीशिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् सो भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्रीशिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः।
गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री शिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्ष्यां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः
नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री शिवरक्षा स्तोत्रम्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्ष्यां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्।
ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री सत्यनारायण स्तोत्रम्। सत्यावताररूपाय मङ्गलाभरणाङ्ग्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्।